नमः। श्री दुर्गा सप्तशतीय षष्ठोऽध्यायः। धूम्रलोचनवधः। ध्यानम्। ॐ नागाधीश्वरविष्टरां फणिफणोत् तं सौररत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोभासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकर्ण्यावचो देव्याः साधूतोमर्षपूरितः समाचष्टा समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुरराट्ततः सक्रोधः प्राह दैत्यानाम् अधिपं धूम्रलोचनम् हे धूम्रलोचनाशुत्वं स्वसैन्यपरिवारितः तामानय बलादुष्टां केशाकर्षणविह्वलां तत्परित्राणदः कश्चित् यदि वोत्तिष्ठते परः स हन्तव्योमरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतषष्ट्या सहस्राणाम् असुराणां धृतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोचः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्यभवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलां। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्ताम् असुरो धूम्रलोचनः हुंकारेणैव तं भस्म सा चकाराम्बिका ततः अतः क्रुद्धं महासैन्यम् असुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैः तथा शक्तिपरश्वधैः ततो धूतसटः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित् करप्रहारेण दैत्यानासेन चापरान् आक्रान्त्या चाधरेणान्यान् जघान स महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठात् अन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षयितं कृत्स्नं देवी केसरिना ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड ये मुण्डबलैः बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैः असुरैर्विनिहन्यताम् तस्यां हतायां दृष्ट्वायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तमथाम्बिकाम् इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे
ಶ್ರೀದೇವಿ ಮಹಾತ್ಮ್ಯೆ ಧೂಮ್ರಲೋಚನವಧೋ ನಾಮ ಷಷ್ಠೋಧ್ಯಾಯ. ಧನ್ಯವಾದಗಳು.